यतोऽनन्तशक्तिरनन्ताश्च जीवा यतो निर्गुणादः प्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासीत् जगत् सर्वमेतत् तत्थवज्जासनो विश्वगोप्ता तथेन्द्रादयो देवसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः। यतो वह्निभानुभवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतस्थावरा जङ्गमा वृक्षसङ्घाः सदा तं गणेशं नमामो भजामः। यतो दानवाः किन्नरा यक्षसङ्घा यतश्चारणा वारणा स्वापदाश्च यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षो यतः सम्पदो भक्तसन्तोषदास्यः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षो यतः सम्पदो भक्तसन्तोषदास्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तविघ्नास्तदानेकरूपः यतः शोकमोहौ यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तखम् यतोऽनेकधा स्वर्गलोकाहिनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेतीति यत्ता गुणन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। श्रीगणेश उवाच पुनरुचे गणाधीश स्तोत्रमेतत् पठेन्नरः त्रिसन्ध्यं त्रिदिनं तस्य सर्वकार्यं भविष्यति। यो जपेदष्टदिवसं श्लोकाष्टकमिदं शुभम् अष्टवारं चतुर्भ्यां तु सोऽयष्टसिद्धिरवाप्नुयात्।
सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीदाय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम् इभवक्त्राय चेन्द्रादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय नायकायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्रात्युषिप्तामृतघटाय च सुरवृन्दनिषेव्याय चेष्टदायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्रात्युषिप्तामृतघटाय च सुरवृन्दनिषेव्याय चेष्टदायास्तु मङ्गलम् चतुर्भुजाय चन्द्रार्धविलसन्मस्तकाय च चरणावनतानन्ततारणायास्तु मङ्गलम् वक्रतुण्डाय वटवे वन्याय वरदाय च विरूपाक्षसुतायास्तु मङ्गलम् प्रमोदमोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टापापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनाथाय मङ्गलं हरसूनने मङ्गलं विघ्नराजाय विघ्नहर्त्रेस्तु मङ्गलम् श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये इति श्रीगणेशमङ्गलाष्टकम् मुदाकरात्तमोदकम् सदा विमुक्तिसाधकम् कलाधरावतंसकम् विलासिलोकरक्षकम् अनायकैकनायकम् विनाशिते भदैत्यकम् नताशुभाशुनाशकम् नमामि तं विनायकम् न ते तरातिभीकरम् नवोदितार्कभास्वरम् नताधिकापदुद्धरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करम् निरस्तदैत्यकुञ्जरम्
महागणेश पञ्चरत्नमादरेण यो हिन्वहम् प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषताम् सुसाहितीं सुपुत्रताम् समाहितायुरष्टभूतिमभ्युपैति सोऽचिरात् शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। गणानामधिपश्चण्डो गजवक्त्रस्त्रिलोचनः प्रसन्नो भव मे नित्यं वरदातर्विनायक सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो फालचन्द्रो गजाननः द्वादशैतानि नामानि गणेशस्य तु यः पठेतु विद्यार्थी लभते विद्यां धनार्थी विपुलं धनम् इष्टकामं तु कामार्थी धर्मार्थी मोक्षमक्षयम् विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते इति मुद्गलपुराणोक्तं श्रीगणेशद्वादशनामस्तोत्रं सम्पूर्णम्। अनिर्वाच्यं रूपं स्तवना निकरो यत्र गलितः अथा वक्ष्ये स्तोत्रं प्रथमा पुरुषस्यात्र महतः यतो जातं विश्वस्थितिमपि सदा यत्र विलयः स कीदृग्गीर्वाणः सुनिगमनुतः श्रीगणपतिः। गकारो हेरम्बः सगुण इति पुन्
निर्गुणमयो द्विधाप्येको जातः प्रकृतिपुरुषो ब्रह्म हि गणः सचेशश्चोत्पत्ति स्थितिलयकरोऽयं प्रमथको यतो भूतं भव्यं भवति पतिरीशो गणपति गकारः हे गकारः कण्ठोर्ध्वं गजमुखसमो मर्त्यसदृशो मैकारः कण्ठाधो जठरसदृशाकार इति च अधोभावः कट्यां चरण इति हि शोऽस्य च तमः विभातीत्थम् नाम त्रिभुवनसमम् भूर्भुवः सुवः गणाध्यक्षो ज्येष्ठः कपिलापरो मङ्गलनिधिः दयाळुर्हेरम्बो वरद इति चिन्तामणिरजः वरानीशो तुङ्दिर्गजवदना नामा शिवसुतो मयूरेशो महेशोऽयं विष्णुः सकविरविरिन्दु कमलजः क्षितिस्थोऽयं वहनिश्वसन इति खं त्वद्रिरुदधिः कुजस्तारः शुक्रो पुरुरुडुबुधो गुच्छधनदो यम पाशीकाव्यः शनिरखिलरूपो गणपतिः मुखं वह्नि पादौ हरिरसि विधाता प्रजननं रविर्नेत्रे चन्द्रो हृदयमपि कामोऽस्य मदन करौ शुक्रः कट्यामवनिरुदरं भाति दशनं गणेशस्यासन् वै क्रतुमय वपुश्चैव सकलं सिते भाद्रे मासे प्रतिशरदि मध्याह्नसमये मृदो मूर्तिं कृत्वा गणपतितिथौ धुन्दी सदृशी समर्चत्युत्साह प्रभवति महान् सर्वसदने विलोक्यानन्दस्ता प्रभवति नृणां विस्मयायति गणेशदेवस्य माहात्म्यमेतद्यः श्रावयेद्वापि पठेच्च तस्य क्लेशालयं यान्ति लभेच्च शीघ्रं श्रीपुत्रविद्यार्थिगृहं च मुक्तिम् इति श्रीगणेश महिम्नस्तोत्रं वरः श्री गुरुभ्यो नमः।
ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पते आनः शृण्वन्नोतिभिः सीदसादनम् ॐ श्री गुरुभ्यो नमः हरि ओम् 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 ॐ श्री गुरुभ्यो नमः हरि गणपतिं त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पते आनः शृण्वन्नोतिभिः सीदसादनम् ॐ श्री ॐ नमः हरे ॐ नमः हरे ॐ श्री गुरुभ्यो नमः हरि ओम् ॐ श्री महागणपतये नमः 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 ॐ जय गणनायक विनायक आरती तीयवे बाप्पा मोरया मोदमुतो जय जय विनायक आरती तीयवे बाप्पा मोरया मूषिकवाहन विनायक मंगళమూలం సిద్ధి వినాయక విఘ్నాలను తొలగించు దయామయ భక్తుల కొరకై నిలువవయ్యా ఓ నమః శివాయ జై శంభో ఆరతి తీయవే హర హర
లోకమంతా రక్షించు శంభో భక్తుల హృదయములో వెలసే శంభో గణేశ శివ హారతి కలిసేను దివ్య జ్యోతి లోకమంతా నిండేను జై జై గణపతి బప్పా మోరయా హర హర మహాదేవ శంభో శంకరా బప్పా మోరయా వినాయక శివ శంభో జై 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 ఓం శ్రీ స్వామినే శరణమయ్యప్ప హరిహర సుతనే శరణం అయ్యప్ప ఆపద్బాంధవనే శరణం అయ్యప్ప అనాథరక్షకనే శరణం అయ్యప్ప అఖిలాండ బ్రహ్మాండ నాయకనే శరణం అయ్యప్ప అన్నదాన ప్రభువే శరణం అయ్యప్ప అరియాంగావే శరణం అయ్యప్ప ఆర్చన్ కోవిల్లరసే శరణం అయ్యప్ప కుళత్తపులై బాలకనే శరణం అయ్యప్ప ఎరుమేలి శాస్తనే శరణం అయ్యప్ప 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 వావరు స్వామినే శరణం అయ్యప్ప కన్నిమూల మహాగణపతియే శరణం అయ్యప్ప నాగరాజవే శరణం అయ్యప్ప మాలికాపురత్తదులోకదేవి శరణం అయ్యప్ప మాతాయే కురుప్ప స్వామియే శరణం అయ్యప్ప సేవిప్పవర్కానందమూర్తియే శరణం అయ్యప్ప కాశీవాసియే శరణం అయ్యప్ప హరిద్వార నివాసియే శరణం అయ్యప్ప శ్రీరంగపట్టణవాసియే శరణం అయ్యప్ప కరుప్పతూరువాసియే శరణం అయ్యప్ప గొల్లపూడి ధర్మశాస్త్రావే శరణం అయ్యప్ప సద్గురునాథనే శరణం
धर्मशास्त्रवे शरणं मय्यप्पा शरणु घोष प्रियवे शरणं मय्यप्पा कान्तिमलैवासने शरणं मय्यप्पा பொன்னம் பலவாசியே சரணம் ஐயப்பா பந்தள சிசுவே சரணம் ஐயப்பா வாவரின் தோழனே சரணம் मोहिनी सुतवे शरणं अय्यप्पा कण्कण्ड दैवमे शरणं अय्यप्पा कलियुग वरदने सर्वरोग निवारण धन्वन्तरि मूर्तिये शरणं अय्यप्पा महिषी मर्दने शरणं अय्यप्पा पूर्ण पुष्कळनाधने शरणं अय्यप्पा वनपुलिवाहनने शरणं अय्यप्पा भक्तवत्सलने शरणं अय्यप्पा भूलोकनाथने शरणं अय्यप्पा ऐन्दुमलै वासवे शरणं अय्यप्पा परगिरीसने शरणं अय्यप्पा येदुमुडि प्रियने शरणं अय्यप्पा अभिषेक प्रियने शरणं अय्यप्पा मागार्जुन सागरुहर्मशास्त्रवे शरणं अय्यप्पा शान्तमूर्तये शरणं अय्यप्पा पदुनेलदळदेरे अधिपतिये शरणं अय्यप्पा कट्टाळरानेश्वरे शरणं अय्यप्पा ओंकारपुरुडे शरणं अरुणोदयसङ्काशं नीलकुण्डलधारणं नीलाम्बरधरं देवं वन्देऽहं ब्रह्मनन्दनम् दयसङ्काशं नीलकुण्डलधारणं नीलाम्बरधरं देवं वन्देऽहं ब्रह्मनन्दनम् चापबाणं वामहस्ते
व्याढ्लारूरं रक्तनेत्रं स्वर्णमाला विभूषणम् वीरापट्टधरं देवं वन्देऽहं शम्भुनन्दनम् अरुणोदयसङ्काशं नीलकुण्डलधारणं नीलाम्बरधरं देवं वन्देऽहं वन्दनन्दनम् किङ्किण्योड्यानभूतेशं पूर्णचन्द्रनिभाननम् किरातरूपशास्तारं वन्देऽहं आदनन्दगं चूर्णोदयसङ्काशं नीलकुण्डलधारणं नीलाम्बरधरं देवं वन्देऽहं ब्रह्मनन्दनम् भूतभेतालसंसेव्यं काञ्चनात्रिनिवासितम् मणिकण्ठमिति ख्यातं वन्देऽहं शक्तिनन्दनम् औणोदयसङ्काशं नीलकुण्डलधारणं नीलाम्बरधरं देवं वन्देऽहं ब्रह्मनन्दनम् अलोकवीरं महापूज्यं सर्वरक्षाकरं विभुं पार्वतीहृदयानन्दम् शास्तारं प्रणमाम्यहम् स्वामिये शरणं मय्यप्पा स्वामिये शरणं मय्यप्पा विप्रपूज्यं विश्ववन्द्यं विष्णुशम्भोः प्रियं सुतं क्षिप्रप्रसादनिरतं शास्तारं प्रणमाम्यहम् स्वामिये मातङ्गगमनं कारुण्यामृतपूरितं सर्वविघ्नहरं देवं शास्तारं प्रणमाम्यहम् ॐ स्वामिये
शरणं मेयप्पा अस्मत्कुलेश्वरं देवमस्मच्छत्रुविनाशनम् अस्मदिष्टप्रदातारम् शास्तारं प्रणमाम्यहम्। ॐ स्वामिये शरणं मेयप्पा पञ्चरत्नाख्यमेतत्योरित्यं शुद्धपटेन्नरहम् तस्य प्रसन्नो भगवान् शास्ता वसति मानसे। ॐ स्वामिये शरणं मय्यप्पा। भजनन्दकुमारं सर्वसुखसारं तत्त्वविचारं ब्रह्मपरम् सुन्दरगोपालं उरवनमालालं नयनविशालं दुःखहरं बृन्दावनचन्द्रम् आनन्दकन्दं परमानन्दं धरणिधरम् भजनन्दकुमारं सर्वसुखसारं तत्त्वविचारं ब्रह्मपरम् सुन्दरवारिजवदनं निर्जितमदनं आनन्दसदनं मुकुटधरम् गुञ्जाकृतिहारं विपिनविहारं परमोदारं क्षीरहरम् भजनन्दकुमारं सर्वसुखसारं तत्त्वविचारं ब्रह्मपरम् शोभितसुखमूलं यमुनाकूलं निपटातूलं सुखदतरम् मुखमण्डितरेणुं चारितधेनुं वादितवेणुं मधुरसुरम् भजनन्दकुमारं सर्वसुखसारं तत्त्वविचारं ब्रह्मपरम् शिरमुकुटसुदेशं कुञ्चितकेशं नटवरवेशं कामवरम् मायाकृतमनुजं हलधरानुजं प्रतिहतदनुजं भारहरम् भजनन्दकुमारं सर्वसुखसारं तत्त्वविचारं ब्रह्मपरम् हिन्दीवरभासं प्रकटसरासं कुसुमविकासं वंशधरम् हृत्मन्मथमानं रूपनिधानं कृतकलगानं चित्तहरम् भजनन्दकुमारं सर्वसुखसारं तत्त्वविचारं ब्रह्मपरम् अतिपरमप्रवीणं पालितदीनं हत्ताधीनं
कर्मकरम् मोहनमतिधीरं फणिबलवीरं हतपरवीरं तरलतरम् भजनन्दकुमारं सर्वसुखसारं तत्त्वविचारं ब्रह्मपरम् जलधरद्युतियङ्गं ललितत्रिभङ्गं बहुकृतिरङ्गं रसिकवरम् गोकुलपरिवारं मदनाकारं कुञ्जविहारं गोदतरम् भजनन्दकुमारं सर्वसुखसारं तत्त्वविचारं ब्रह्मपरम् वन्दितयुगचरणं पावनकरणं जगदुद्धरणं विमलधरम् काळियशिरगमनं कृतफणिनमनं घातितयमनं मृदुलतरम् भजनन्दकुमारं सर्वसुखसारं तत्त्वविचारं ब्रह्मपरम् भजनन्दकुमारं सर्वसुखासारं तत्त्वविचारं ब्रह्मपरम् वसेति श्रीमद्वल्लभाचार्य विरचित श्री नन्दकुमाराष्टकमु भसेन्द्य विरचित श्री मसेति श्रीमद्वल्लभाचार्य विरचित श्री नन्दकुमाराष्टकमु भसेन्द्य विरचित श्री सत्यं ज्ञानमनन्तं नित्यम् अनकाशं परमाकाशम् गोष्ठप्राङ्गणलोलमनायासम् प्रणमत गोविन्दं परमानन्दम् मृत्स्नामत्सीति यशोदाताडनं शैशवसन्त्रासविस्मयम् व्याधितवक्त्रालोकितलोकाळी प्रणमत गोविन्दं परमानन्दम् त्रैलोक्यभुवि रघुनं क्षितिभारघ्नं भवरोगघ्नं नवनीताहारमनाहारम् प्रणमत गोविन्दं परमानन्दम् गोपालं लीलाविग्रहगोपालं गोपीखेलन गोवर्धनधरणं गोपीनाम गोविन्दस्फुरणम् प्रणमत गोविन्दं परमानन्दम् गोपीमण्डलगोष्ठीभेदम् धूलीधूसरसौभाग्यम् भक्तिगृहीतानन्दचिन्त्यम् प्रणमत गोविन्दं परमानन्दम् योषिद्वस्त्रापहरणलीला
मानसवन्द्यपदद्वन्द्वम् अशेषगुणाब्धिसौन्दर्यम् प्रणमत गोविन्दं परमानन्दम् सै गोविन्दाष्टकं पठिस्ते सर्वपापविमोचनम् भक्तहृदयनन्दनम् प्रणमत गोविन्दं परमानन्दम् सराय महायोगपीठे तटे भीमरथ्या वरं पुण्डरीकाय दातुं मुनीन्द्रैः समागत्य तिष्ठन्तमानन्दकन्दं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् तटिद्वाससं नीलमेघावभासं रमामन्दिरं सुन्दरं चित्प्रकाशम् वरं त्विष्टकायां समन्यस्तपादं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् प्रमाणं भवाब्धेरिदं मामकानां नित्यं मकराभ्यां धृतो येन तस्मात् विधातुर्वसत्यै धृतो नाभिकोशः परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् स्फुरत्कौस्तुभालङ्कृतं कण्ठदेशे श्रियाजुष्टकेयूरकं श्रीनिवासं शिवं शान्तमीड्यं वरं लोकपालं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् शरच्चन्द्रबिम्बाननं चारुहासं लसत्कुण्डलाक्रान्तगण्डस्थलान्तं जपारागबिम्बाधरं कञ्जनेत्रं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् किरीटोज्ज्वलत् सर्वदिक्प्रान्तभागं सुरैरर्चितं दिव्यरत्नैरनर्घैः त्रिभङ्गाकृतिं बर्हमाल्यावतंसं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् विभुं वेणुनादं चरन्तं दुरन्तं स्वयं लीलया गोपवेशं दधानं गवां बृन्दकानन्ददं चारुहासं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् अजं रुक्मिणी प्राणसञ्जीवनं तं परं धाम कैवल्यमेकं तुरीयम् प्रसन्नं प्रपन्नार्थिहं देवदेवं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् मोयिति श्रीशङ्कर भगवत्पादाचार्य विरचितं श्रीपाण्डुरङ्गाष्टकं गाचकम् नमामीश्वर
सुश्वासकं पत्रिरेखाङ्ककं स्थितग्रैव दामोदरं भक्तिबद्धम् इति दृक्स्वलीलाभिरानन्दकुण्डे स्वघोषं निमज्जन्तमाख्यापयन्तं तदीयेषिताज्ञेषु भक्तैरजितत्वं पुनः प्रेमतस्तं शतावृत्ति वन्दे वरं देव मोक्षं न मोक्षावधिं वा न चान्यं वृणेऽहं वरेशादपिह इदं तेव पुरनाथ गोपालबालं सदा मे मनस्याविरास्तां किमन्नै इदं ते मुखाम्भोजमत्यन्तनीलै वृतं कुन्तलैः स्निग्धरक्तैश्च गोप्या मुहुश्चुम्बितं बिम्बरक्तधरं मे मनस्याविरास्तामलं लक्षलाभैः नमो देव दामोदरानन्त विष्णु प्रसीद प्रभो दुःखजालाब्धिमग्नं कृपादृष्टिवृष्ट्यातिदीनं बतानुगृहाणेश मामज्ञमेध्यक्षिदृश्यः कुबेरात्मजौ बद्धमूर्तैव यद्वत् त्वया मोचितौ भक्तिभाजौ कृतौ च तथा प्रेम भक्तिं स्वकं मे प्रयच्छ न मोक्षे ग्रहो मे अस्ति दामोदरेह नमस्ते अस्तु दाम्ने स्फुरदीप्तिधाम्ने त्वदीयोदरायाथ विश्वस्य धाम्ने नमो राधिकायै त्वदीयप्रियायै नमो अनन्तलीलाय देवाय तुभ्यम् इति श्रीमद्पद्मपुराणे श्रीदामोदराष्टकम् कलितकनकचेलं कण्डितापत्कुचेलं गलधृतवनमालं गर्वितारातिकालं कलिमलहरशीलं कान्तिधूतेन्द्रनीलं विनमदवनशीलं वेणुगोपालमीडे व्रजयुवतिविलोलं वन्दनानन्दलोलं करधृतगुरुशैलं कञ्जगर्भादिपालम् अभिमतफलदानं श्रीजितामर्त्यसालं विनमदवनशीलं वेणुगोपालमीडे घनतरकरुणाश्रीकल्पवल्यालवालं कलशजलधिकन्यामोदकश्रीकपोलम् दुषितविनतलोकानन्तदुष्कर्मतुलं विनमदवनशीलं वेणुगोपालमीडे शुभदसुगुणजालं सूर्य
जतति करालं दिव्यदारायितेलं मृदुमधुरवच श्री दूरितश्रीरसालं विनमदवनशीलं वेणुगोपालमिरीडे मृगमदतिलकश्रीवेदुरस्वीयफालं जगदुदयलय स्थित्यात्मका
सर्वस्वं श्रीमद्गोकुलमण्डनं श्रीमद्गोकुलदृक्तारा श्रीमद्गोकुलजीवनं श्रीमद्गोकुलमात्रेश श्रीमद्गोकुलपालकः श्रीमद्गोकुललीलाब्धिः श्रीमद्गोकुलसंश्रयः श्रीमद्गोकुलजीवात्मा श्रीमद्गोकुलमानसः श्रीमद्गोकुलदुःखघ्नः श्रीमद्गोकुलवीक्षितः कामदः श्रीमद्गोकुलराकेश श्रीमद्गोकुलतारकः श्रीमद्गोकुलपद्मालिः श्रीमद्गोकुलसंस्तुतः श्रीमद्गोकुलसङ्गीतः श्रीमद्गोकुललास्यकृत श्रीमद्गोकुलभावात्मा श्रीमद्गोकुलपोषकः श्रीमद्गोकुलमुदितः श्रीमद्गोकुलगोपीशः श्रीमद्गोकुललालितः श्रीमद्गोकुलभवक्षणा श्रीमद्गोकुलसर्वकृत् इमानि श्रीगोकुलेश नामानि वदने मम वसन्तु सन्ततं चैव लीला च हृदये सदा श्रीविठ्ठलेश्वरा विरचितं श्री गोकुलाष्टकम् अच्युतं केशवं कृष्णदामोदरं रामनारायणं जानकीवल्लभम् अच्युतं केशवं कृष्णदामोदरं रामनारायणं जानकीवल्लभम् कांसवं सहरं कुञ्जबिहारी गोपीजनवल्लभं यशोदानन्दनम्
शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्विरदवक्त्राद्या पारिषद्या परश्यतम् विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये ॐ शुक्लवे व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकलमशम् पराशरात्मजं वन्दे शुकतातं तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनातः विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकं दैवतं लोके किं वा एप्येकं परायणं स्तुवन्तः खं कमर्चन्तः प्राप्नुयुर्मानवः शुभम् को धर्म
सहस्रस्य वेदव्यासो महामुनिः छन्दो अनुष्टुप् तथा देवो भगवान् देवकीसुतः अमृतां सुद्भवा भानुनिधि बीजम् देवतूनां दमः सस्रेकसप्तहे उद्भवहं शुभलो देवैते परमामन्तम् शल्भदान्दके चक्के पुहि विलयम् शारीभदन्ताददाधर इत्यस्वन् रभागपाणिरंशुभायते नृत्वन् त्रिसामासावकः सनेति कवचम् वाणन्दं परब्रह्मयोनिः ऋतुः सदुर्शमः काला इति तत्तुन्धः सै विस्मरोपयितु चोरम् श्रीनहारिष्णवुमेत्येके सहिष्ये रामजुत पारायणारण्योगः कृष्णं विष्णुर्वशत्कार इत्युयष्टाचो नमः अमृताशुद्धवो भानुरिति तर्जनीभ्यां नमः ब्रह्मणयो ब्रह्मकृत् ब्रह्मेति मध्यमाभ्यां नमः सुवर्णबिन्दुरक्षोभ्य इति अनामिकाभ्यां नमः निमिषो निमिषस्रग्वीति कनिष्ठिकाभ्यां नमः रथाङ्गपाणिरक्षोभ्य इति करतलकरपृष्ठाभ्यां नमः अङ्गन्यासः सुरेतः सुमुखः सूक्ष्म इति ज्ञानाय हृदयाय नमः सहस्रमूर्तिः विश्वात्मा इति ऐश्वर्याय शिरसे स्वाहा सहस्रार्चिः सप्तजिह्व इति शक्त्यै शिखायै वषट् त्रिसामासामगस्सामेति बलाय कवचाय हुम् रथाङ्गपाणिरक्षोभ्य इति नेत्राभ्यां वौषट् शाङ्गधन्वा गदाधर इति वीर्याय अस्त्राय फट् ऋतुः सुदर्शन काल इति दिग्बन्धः क्षीरोधन्वत्प्रदेशे शुचिमणि विलसत्सैकते मौक्तिकानां मालाय दस्फटिकमणिनिभै